गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। श्रीगुरुभ्यो नमः। हरिः ओम्। जज्ञेनाजज्ञामाजाजान्तदेवास्ता निधरं माणिप्रथमान्यासन्ना पूर्वे साध्याः सन्ति देवाः। जज्ञेनाजज्ञामा जज्ञाञ्जज्ञेना जज्ञेनाजज्ञामा जज्ञामाजाजान्त अजाजान्त जज्ञाञ्जज्ञेना जज्ञेनाजज्ञामा जज्ञामाजाजान्त अजाजान्त देवाः देवा अजाजान्त जज्ञेना जज्ञेना जज्ञामा जज्ञामाजाजान्त अजाजान्त देवाः देवास्तानि तानि देवा अजाजान्त जज्ञेना जज्ञेना जज्ञामा जज्ञामाजाजान्त अजाजान्त देवाः देवास्तानि तानि धर्माणि तानि देवा अजाजान्त जज्ञेना जज्ञेना जज्ञामा जज्ञामाजाजान्त अजाजान्त देवाः देवास्तानि तानि धर्माणि प्रथमानि धर्माणि तानि देवा अजाजान्त जज्ञेना जज्ञामा जज्ञामाजाजान्त अजाजान्त देवाः देवास्तानि तानि धर्माणि प्रथमान्यासन्ना आसन् प्रथमानि धर्माणि तानि देवा अजाजान्त जज्ञेना जज्ञामा जज्ञामाजाजन्त आजाजन्त
सचन्त देवाः देवास्तानि तानि धर्माणि धर्माणि प्रथमानि प्रथमान्यासन्ना आसन्नित्यासन्ना तेह हते तेह हनाकम्मा नाकगुंहते तेह हनाकम्मा नाकं महिमानः महिमानो नाकगुंहते तेह हनाकम्मा नाकं महिमानः महिमानः सचन्त सचन्त महिमानो नाकगुंहते तेह हनाकम्मा नाकं महिमानः महिमानः सचन्त सचन्त दत्र सचन्त महिमानो नाकगुंहते तेह हनाकम्मा नाकं महिमानः महिमानः सचन्त सचन्त दत्र पूर्वे दत्र सचन्त महिमानो नाकगुंहते तेह हनाकम्मा नाकं महिमानः महिमानः सचन्त सचन्त दत्र पूर्वे साध्याः पूर्वे दत्र सचन्त महिमानो नाकगुंहते तेह हनाकम्मा नाकं महिमानः महिमानः सचन्त सचन्त दत्र पूर्वे साध्याः सन्ति साध्याः पूर्वे दत्र सचन्त महिमानो नाकगुंहते तेह हनाकम्मा नाकं महिमानः महिमानः सचन्त सचन्त दत्र पूर्वे साध्याः सन्ति देवाः सन्ति साध्याः पूर्वे दत्र सचन्त महिमानो नाकगुंहते तेह हनाकम्मा नाकं महिमानः महिमानः सचन्त दत्र पूर्वे साध्याः
सन्ति देवाः देवा इति देवाः